ॐ महादेव्यै नमः। श्लोकम् 6. धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्दो मलयमरुदायो धनरतः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपां कात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्जीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं सृणमपि ददाना करतलैः पुरस्तादास्तां न पुरमथितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविडपि वाडी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्जे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं। महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुदमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमभिभित्वा कुलपतं सहस्रारे पद्मे सहरहसि पद्या विहरसे। सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे குஹரிணி. இதன் முழு பிளேலிஸ்டிற்கு சேனலை சப்ஸ்கிரைப் செய்யவும். ஓம் மகாதேவியை நமஹ.